नो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रा आयुवो रक्षितारो ओ दिवे दिवे देवानाम् भद्रासु मतिर्जूयतान् देवानाम् रातिरभिनो निवर्तताम् देवानाम् सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदा आहूमहे वयं भगम् मित्रमदितिं दक्षमस्रिधम् अर्यमणौ वरुणं सोममश्विना सरस्वती नः सुभगामयस्करत् तन्नो वातो ओमयो भुवा आतु भेषजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावा आणः सोमसुतो ओमयो भुवस्तदश्विना शृणुतन्धिष्ण्या युवम् तमीशा आनञ्जगतस्तस्थुषस्पतिन् धियञ्जिन्वमवसे हूमहे वयम् पूषा नो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वा मरुतः पृश्निमातरः शुभय्या वा आनो विदथे एषु जग्मयः अग्निजिह्वा मनवसूरचक्षसो विश्वे एनो देवा अवसागमन्निहा भद्रं कर्णे एभिश्रुणुयाम देवा भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवां सस्तनूभिर्व्यशेम देवहितै यदायुः शतमिन्नु शरदो अन्तिदेवा यत्रा आनश्चक्रा जरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारी ईर्षतायुर्गन्तो ओहो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे ए देवा अदितिः पञ्च जना अदितिर्जातमदितिर्जनित्वम् ॐ शान्तिः शान्तिः शान्तिः।